కళ్యాణోత్సవానికి కాను విచ్చేసిన భక్తులందరూ కూడా సంకల్పం చెప్పుకోవాలండి. ముందుగా నేను చెప్తాను, తర్వాత మీరు పలకండి. చెప్పండి. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థ విధే విఖనసే నమః. శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భరతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీకృష్ణా కావేర్యోః మధ్యప్రదేశే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాసస్వామినః దివ్యసన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ మమ. ఇప్పుడు మీ యొక్క గోత్రములు చెప్పుకోవలను. నామధేయస్య. ఇప్పుడు మీ యొక్క పేర్లు చెప్పుకోవలను. ధర్మపత్ని సమేతస్య. ఇప్పుడు మీ యొక్క భార్య పేరు చెప్పుకోవలను. సపుత్రకస్య. ఇప్పుడు మీ యొక్క పిల్లల పేర్లను చెప్పుకోవలను. మీ యొక్క కోరికలను ప్రార్థనలు స్వామివారికి మనసులో విన్నవించుకోవలసింది. చెప్పండి. మమ సహ కుటుంబానాం సబాంధవానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః పరిపూర్ణ అనుగ్రహ కృపాకటాక్ష వీక్షణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీనివాసస్వామినః ప్రీత్యర్థం వైవాహిక మహోత్సవం శ్రీవైఖానస భగవచ్చాస్త్ర ఉక్తమార్గేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు.
शक्तिन् वितन्वन् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तथैव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं लाभस्तेषां जगस्तेषां कुतस्तेषां पराभवः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवाननुमन्यतां प्राणानागिम्याम् पूर्भवस्वरो मध्यपूर्वोक्त एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य शेषाचलक्षेत्रे वासनः श्री श्रीनिवासस्वामिनः प्रीत्यर्थं लोकक्षेमार्थं क्रियमाण वैवाहिक महोत्सव कर्माङ्गम् अद्य क्रियमाण सर्वकर्मसु सर्वोपकरणत्रव्यशत्यर्थं सर्वत्र प्रोक्षणार्थं सुपुण्याः कर्म करिष्यन् आदौ निर्विघ्नेन परिसमा अवाप्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गकरकाराधनं करिष्ये ओम धारासु सप्तसु चमानशेषु सरस्सरित्सु परिपूरितेषु अपो विगृह्णन् प्रतिपादयिष्ये गृणोमि दत्तागुं शुचिरगुं सुशर्मा एतेषु तम्वरुणये सहस्रं यत्निगा पाशाविततात् पुरुत्रा तेभ्यो न इन्द्रः सवितोत विष्णुर्विश्वे देवा अमुञ्चन्तु मरुतस्वस्याम् ओं वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः पुष्पेण आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आत्मनीयं समर्पयामि वरुणाय नमः पुण्यपुष्पै पूजयामि वरुणाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा अवाप्यर्थं विश्वक्सेनाराधनं करिष्ये ओमाग्नेयोगस्मात् यदामहे त्वा विश्वेशुता त्वं महितोर्शम्भो वैराजन्ते सुहृतन्यसत्तां पद्माकारमण्डले ॐ विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि सूत्रपतिमावाहयामि जगामावाहयामि सूत्रपति जगासहित श्री विश्वक्सेनाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आत्मनीयं समर्पयामि पुण्यपुष्पे पूजयामि विश्वक्सेनाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि विश्वक्सेनाय नमः सर्वोपचारान् समर्पयामि भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्तितु प्रोक्षितमस्तु प्रजापतिप्रकृतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतगः शुभानि वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतगः शुभानि वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतगः शुभानि वर्धन्तां शुभानि अतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पुष्कतगतो कृतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवेव चक्षुरादतं तद्विप्रासो विपन्यवो जाकृवागं सस्समिन्धते विष्णोर्यत्परमं पदं भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्गजत्राः स्त्रैरङ्गैस्तुष्टुवागं सस्तनोभिर्व्यशेम देवहितं यदायुः श्रुतमिन्नु शरदो अन्तिदेवागत्रानश्चक्रादरसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारे ऋषता गुर्गन्तोः अदितिर्त्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् यत्पुण्यन्नक्षत्रं तत्पत्कुरुवेतोपव्युषम् यदा वै सूर्य उदेति अथ नक्षत्रं नयति यावदि तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावति कुर्वेत यत्कार्ये स्यात् पुण्याः एव कुरुते ओम भूः
శ్రీనివాసస్వామినः వైవాహికోత్సవకర్మాంగం పుణ్యాః భగవద్జనకర్మణి పుణ్యాహం భవంతో భవంతు పుణ్యాహం కర్మణోస్తు స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తిం భవంతో భవంతు కర్మణే స్వస్తి రుద్ధ్యాస్మ హవ్యైర్నమసోపసత్యాం రుద్ధిం భవంతో భవంతు కర్మ రుద్ధ్యతాం రుద్ధిః సమృద్ధిః పుణ్యాహం సమృద్ధిః ఆపోహిష్టామయో భవస్థాన ఊర్తే దధాతనాం మహేరణాయ చక్షుషే యోమశ్రవతమోరసస్తస్య భాజగతే హనః ఉషదేరివ మాతరః తస్మా రంగమామమోజస్య క్షయాయ జన్మథాం ఆపో జనయథాచనః येन देवाः पवित्रेणाम् आत्मानं पुनते सदा तेन सहस्रधारेणां पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मां जातवेदामोर्जगन्त्या पुनातु तच्छंयोरावृणीमहे गातुं यज्ञायां गातुं यज्ञपतगे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां दिशि देवाऋत्विजो मार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्तां प्रतीच्यां दिशि गृहाः पशवो मार्जयन्तामुदीच्यां दिश्याप ओषधयो वनस्पतयो मार्जयन्तामूर्धायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् अधोधराधरीर्नागेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रतिजानी यस्मान् स्वावेशो अनमीवो भवानः यत्वेमहे प्रतितन्नो जुषुष्वा शन्न एधित्विपदे सञ्चतुष्पदे वास्तोष्पदे शक्मगा सकुंसुताते सक्षेमहिरन्वगा गातुमत्या आवह क्षेम उत योगे वरन्नो यूयं पादस्वस्तिभिः सदा नः अमीवः वास्तोष्पदे विश्वारूपाण्याविशन् सखाशुषेव एधिनः वरुणाय नमः विश्वक्सेनाय नमः पुनः समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः सर्वोपचारान् समर्पयामि यथा सुखं यथा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
रक्षाबन्धनपूजां च करिष्ये ॐ शुचिवो हवियागिति प्रोक्ष्यां शन्नो निधत्तां तपसो जिहत्तां स्वयंवरग्रे मृतगे मृतायां ॐ शेषमावाहयामि सहस्रीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि शेषाय नमः इदमासनं शेषाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि शेषाय नमः गुरोपहारं निवेदयामि ताम्बूलं समर्पयामि शेषाय नमः सर्वोपचारान् समर्पयामि ॐ स्वस्ति नो विमीतामश्विना भगस्वस्ति देव्यदितिरनर्वणः स्वस्ति पूषा असुरो दधातु न स्वस्तित्यावा पृथिवी सुचेतुना स्वस्तगे एवागमुपप्रवामहे सोमं स्वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वगणं स्वस्तगे स्वस्तग आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तगे वैश्वानरो वसुरग्निस्वस्तगे देवा अवन्तृभव स्वस्तगे स्वस्ति नो रुद्रः पात्वं हसः स्वस्ति मित्रावरुण स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विव पुनर्तदताघ्नता जानता सङ्गमेमहि स्वस्त्यगनं तार्क्ष्यमरिष्टनेमिं महद्भूतं वागसं देवतानाम् असुरघ्नमिन्द्रसखं समत्सु बृहत्यशो नावमिवारुहेमाम् अम्होमुचमाङ्गिरसङ्गगं च स्वस्त्यात्रेयं मनसा च तार्क्ष्यम् प्रगतपानिशरणं प्रपद्ये स्वस्ति संबाधेष्वभगिन्नो अस्तु शुभगुं शुभम्
कर्मांगम औपासनाग्नौ आघार कर्म करिष्ये एतोन्विन्द्रं स्तवामि शुद्धं शुद्धेन साम्नां मगिदेवात्र विनमागदन्तां मय्या शीरस्तु मगिदेवहूतिः दैव्या होतारावृशन्त पूर्वेरिष्टास्याम तनुवास्वीराः मह्किङ्गिजन्तमुपयानि हव्याकूतिः सत्या मनसो मे अस्तु येनो मानिगाङ्कतमच्चनाहं विश्वे देवासो अधिवोचतामे देवी ईश्वरवीर्न कृणोत विश्वे देवास इह वीरगत्वम् माहास्महि प्रजगामातनोभिर्मारधामत्विषते सोमराजन् उत्थन्यमानमस्यामेध्यमपपाप्मानै यजमानस्य हन्तु शिवानः सन्तु प्रतिदश्चतस्रश्नो माता पृथिवी तोकसाताम् तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् जातवेदो भुवनस्येत्यरणिं गृहीत्वा घृतप्रतीको घृतयो निरग्निर्घृतैः समिद्धो घृतमस्यान्नम् घृतप्रशस्त्वा सरितो वहन्ति घृतं दिवन् यक्षुदेवान् आयुर्दा अग्ने हविषो जुषानो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मतचारगव्यं घृतेव पुत्रमभिरक्षतन्नः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ब्रह्मजिज्ञानं ब्रह्माणमावाहगामि प्रजापतिमावाहगामि पितामहमावाहगामि हिरण्यगर्भमावाहगामि ब्रह्मणे नमः इदमासनं सोमधेनुगं सोममावाहगामि यज्ञाङ्गमावाहगामि इन्दुमावाहगामि चन्द्रमावाहगामि सोमाय नमः इदमासनं ब्रह्मसोमाभ्यां नमः पाद्यमर्घ्यमासमनीयं समर्पयामि ब्रह्मणे नमः सोमाय नमः गणोपहारनिवेदयामि ताम्बूलं समर्पयामि ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि यजमानवाचं यच्छा प्रणयेक्तं देवतावर्थयत्वं नागस्य पृष्ठे यजमानोऽस्तु सप्तऋषीणाम् ॐ प्रोक्षां पात्रादाधावमाधाय वसो सूर्यस्य रश्मिभिः दिवेत्वा अन्तरिक्षायत्वा पृथिव्येत्वा पोषायत्वा ऊर्ध्वबर्हिषत्य ऊर्जा पृथिवीं गच्छता पूषा ते ग्रन्थिं विष्कतो आदित्यव्यञ्जनमसि ऊर्णामृतसन्त्वा स्तृणामि स्वासस्थं देवेभ्यः विष्णोस्तूपोऽसि दक्षिणतो विष्णोस्तूपोऽसि उत्तरतपति इत्येर्गञ्जनमसि विष्णोस्तूपोऽसि विष्णुमावाहगामि महाविष्णुमावाहगामि सदा विष्णुमावाहगामि व्यापिनारायणमावाहगामि श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्योऽसि देवेभ्यः शुन्धस्वाप्तं व्यापो गृहीष्यामि गोवो गृह्णातु सबो गृह्णातु तस्मैवो गृह्णामि पोषागवः ब्रह्मन्नपप्रणेष्यामि सोमापप्रणेष्यामि यजमानवाचं यच्छा प्रणयेक्तं देवतावर्धयत्वं सप्तऋषीणाम् ॐ प्रणयां भोवो जनक्ति सबो जनक्तु संविशन्तान् दैवीर्विषः पात्राणि देवयत्यागे तत्सवितुर्वरेण्यं ब्राह्मेण तीर्थेन प्रजापतिमावाहगामि इन्द्रमावाहगामि अग्निमावाहगामि सोममावाहगामि अग्निशोमावाहगामि प्रजापतिमावाहगामि ब्रह्माणमावाहगामि इन्द्रमावाहगामि वसूनावाहगामि मरुत आवाहगामि रुद्रानावाहगामि अपौपस्पृश्या श्रीविष्णुमावाहगामि बृहस्पतिमावाहगामि मित्रमावाहगामि वरुणमावाहगामि आदित्यानावाहगामि अश्विनमावाहगामि पूषणमावाहगामि कक्षमावाहगामि कक्षदेवता सोममावाहगामि औपासनेक्यमावाहगामि प्रदेवता विश्वान् देवानावाहगामि सर्वदेवानावाहगामि आद्यपात्रे प्रजापतिगे दुष्टुनृपपामि इन्द्रागे दुष्टुनृपपामि अग्नये दुष्टुनृपपामि सोमागे दुष्टुनृपपामि अग्नि सोमाभ्यां दुष्टुनृपपामि ब्रह्मणे दुष्टुनृपपामि इन्द्रागे दुष्टुनृपपामि वसुभ्यो दुष्टुनृपपामि मरुद्भ्यो दुष्टुनृपपामि रुद्रेभ्यो दुष्टुनृपपामि अपौपस्पृश्यां श्रीमहाविष्णवे दुष्टुनृपपामि बृहस्पतिगे दुष्टुनृपपामि मित्राय दुष्टुनृपपामि वरुणाय दुष्टुनृपपामि आदित्येभ्यो दुष्टुनृपपामि अश्वेभ्यां दुष्टुनृपपामि पूष्णे दुष्टुनृपपामि कक्षाय दुष्टुनृपपामि कक्षदेवता सोमागे दुष्टुनृपपामि उपासनेक्नाय दुष्टुनृपपामि देवता विश्वेभ्यो देवेभ्यो दुष्टुनृपपामि सर्वदेवेभ्यो दुष्टुनृपपामि आद्यं द्रव्यदश्वगामि चरुं द्रव्यदश्वगामि अग्नेर्ज्योतिरसीं समिदसि स्वाहा अमृतमसि वारुणमसीम् अंतरितगं रक्षोऽन्तरिता अरातगः प्रत्युष्ठगं रक्ष प्रत्युष्ठा अरातगः चित्पतिस्वापनात्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः वाक्पतिस्वापनात्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्वासवितापनात्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् कृतसम्पूर्णावासमिदो गृहीत्वा मूलाग्राभ्यां कृतज्ञस्पर्शयित्वा अभ्यर्च्याम् अक्षताम् आज्यां चरुभिः वागवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः हुतभहाय नमः हुतासने नमः कृष्णवर्तने नमः देवमुखाय नमः सप्तचक्राय नमः वैश्वानराय नमः जातवेदसे नमः आदितेन मन्यस्वा नवतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसभा
अयंत यत्म आत्मा जातवेदस्तेनेभ्यस्वर्थस्वचेत्नवर्थयतास्मान् प्रजगा पशुभिर्ब्रह्मवत्यसेनान्नात्येनां ब्रह्मन् सोमयित्वमाधात्से आधत्स्वा समेधय स्वाहा आघारमुहूर्तस्मुहूर्तोऽस्तु वायुव्यादाग्नेगान्तं प्रजापतये स्वाहा नैऋत्यादेशानान्तमिन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपौपस्पृश्यां श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासनेज्ञाय स्वाहा अग्निदेवत विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगार्या चरम सावित्र्या गृहीत्वा जक्वा व्याहृतिर्जुहोति ओं भू स्वाहा ओं भुव स्वाहा ओं सुव स्वाहा ओं भूर्भुवस्सुव स्वाहा अतिदेन्वमग्रस्ताः अनुमदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवदविदप्रासाभिः श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् आघारान्ते सर्वप्रायश्चित्तार्थम् अतो देवादिवैष्णवाहुतिर्होष्येति तेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवदविदप्रसुवा ओम अतो देवा अवन्तनोगितो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिस्वाहा इदं विष्णुर्विचक्रमे त्रेधानदधेपदं समूढरस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मानि धारयन् स्वाहा विष्णोः कर्माणि पुष्कतगतो व्रतानि पुष्पशे इन्द्रस्य युज्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पुष्कन्ति सूरयः दिवि विचक्षरादिदग्ग स्वाहा तत्विप्रासो विपञ्जभोजाकृभागं सुस्समिन्धते विष्णोर्यत्परमं पदग्ग स्वाहा ॐ भू स्वाहा ॐ भुव स्वाहा भोगं सुव स्वाहा ओं भूर्भुवस्सुव स्वाहा आदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासाभिः अर्थाधिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविधे विखरसे नमः। अथ भगवतो महापुरुषस्य श्रीपदादिनारायणस्य अचिन्त्या परिमितशक्त्या प्रियमानस्य महाजलौघस्य मध्ये परिभ्रममानानाम् अनेककोटिब्रह्माण्डानामेकतमे पृथिव्यप्तेजो वायुव्याकाशहङ्कारमहदव्यक्ताख्यां सप्तावरणैरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराहकूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् अतलवितलसुतलतलातलरसातलमहातलपातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अधोभागे महानालागमानस्य फणिराजस्य शेषस्य सहस्रफनामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिक्दन्ति शुण्डादण्डोत्तम्भिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजिते इंद्राग्नि यम निरतिवर्णवायु कुबेर ईशानाख्य अष्टलोकपालक परिपालिते लोका लोकाचलवलगिते लवनेक्षुसुरा सर्पिर्दधिक्षीर शुद्धोदकाख्य सप्तार्णव परिवृते जम्बूप्लक्ष कुशक्रोञ्च शाकशाल्मलि पुष्कराख्य सप्तद्वीपद्वीपिते महेन्द्रमलय सह्य सुक्तिमदृक्षवत्विन्ध्य पारियात्राख्य सप्तकुलपर्वत विराजिते भारत किंपुरुष हरीलावृत भद्राश्वकेतुमाल हिरण्यकरमनक कुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे भरतखण्डे महासरोरुहाकार 50 कोटियोजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ती कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे मेरोर्दक्षिणदिग्भागे कृष्णा कावेर्योर् मध्यप्रदेशे श्री आदिवराहक्षेत्रे वेङ्कटाचले श्री श्रीनिवासस्वामिनः दिव्यसन्निधौ सकल जगत् स्रष्टुः परार्थत्वगजीविनो ब्रह्मणो द्वितीय परार्थे प्रथम वर्षे प्रथम पक्षे प्रथमे हनि द्वितीय गामे त्रयोदश घटिका 40 घटिकासु गतासु तृतीय मुहूर्ते प्रथम प्राणायाम काले पुरुहूत नाम धेगेन्द्र समगे पार्थिव कूर्म प्रलगानंत श्वेतवाहन ब्राह्मण सावित्राख्य सप्तकल्पानां मध्ये पंचमे श्वेतवराह कल्पे स्वायंभव स्वारोचषोत्तम तामसरेवत चाक्षुषवैवस्वत सूर्य सावर्णी धर्म सावर्णी दक्ष सावर्णी इंद्र सावर्णी रुद्र सावर्णी वेद सावर्णाख्यां चतुर्दश मन्वन्तराणां मध्ये सप्तमे वैवस्वत मन्वन्तरे तत्रैक सप्तति महायुगानां 27 महायुगेष्वते तेषु तदुपरि 28तमे महायुगे
द्वात्रिंशत्सहस्रान्वित चातुर्लक्षाब्दे वर्तमाने कलियुगे युधिष्ठिर विक्रमार्क शालिवाहन विजयाभिनन्दन नागार्जुन कल्कि भूपाख्य षट्चकानां मध्ये शालिवाहन सखे श्री श्रीनिवास स्वामिनः प्रीत्यर्थं मम अनेक जन्मसु इह जन्मनि च एतत् क्षण पर्यन्तं बाल्य यौवन कौमार वार्धकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंश्यानां मातृवंश्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामा तपसंघात कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणीकृताग्निष्टोमा अतिरात्राप्तोर्याम शान्तपन वाजपेय पौण्डरीकाश्वमेधादि शतक्रतु पुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विध मोक्षफलसिद्ध्यर्थं श्रीलक्ष्मीनारायण प्रीत्यर्थं श्रीवैखानसविधानेन नानाविध शास्त्रोक्तमार्गेण वेदोक्तमार्गेण विकरसोक्तप्रकारेण दिव्य महर्षिभिः उक्त गृह्य धर्मशास्त्र पुराण इतिहास प्रतिपादित कन्यादानकल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये अस्य श्रीमदादिनारायणस्याम् अनेक कोटि ब्रह्मांड नायकस्याम् अनंत कल्याण गुणगण गांभीर्यस्याम् दिव्यमंगल विग्रहस्याम् शंखचक्र गदा शार्ंग पद्मादि कोटि सूर्य प्रकाशस्याम् श्रीमतो वैकुंठ नायकस्याम् श्रीमत् वैखानस भगवच्छास्त्र प्रकारेण आंगीरस बारहस्पत्य भारद्वाज त्रगारशेय प्रवरान्वितं भारद्वाज गोत्रोद्भवस्य पंचविध व्यूह विभेदेन प्रवर्तमानस्य परतत्व विभव व्यूह अंतर्यामि अर्चावतार स्वरूपस्य श्री महाविष्णोः परब्रह्मणोन्नत्रे आंगीरस बारहस्पत्य भारद्वाज त्रगारशेय प्रवरान्वितं भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूल प्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्ति स्थितिलय कारणभूतस्य श्री महाविष्णोः परवासुदेव शर्मणः पौत्राय आंगीरस बारहस्पत्य भारद्वाज त्रगारशेय प्रवरान्वितं भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुटमकुटमनिगन विजृंभित पादार विंदस्य अर्चावतार रूप भगवत प्रद्युम्नावतारस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीरस बारहस्पत्य भारद्वाज त्रगारशेय प्रवरान्वितं भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्य पीतांबरधराय दिव्यमाल्योभिशोभिताय प्रपन्न पारिजाताय निजावताराय स्वर्णगरुड वाहनारूढाय अचिन्त्याद्भुत नित्य यौवन स्वभावलावण्य तेजो रत्नाकराय सकल शाखाध्यागिनो अखिल लोक पवित्राय श्रवण नक्षत्रे मकर राशौ जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्सामाधर्वगण सकल वेद शाखाध्यागिनीं भार्गवच्यवन आप्नुवान और्ववेदल पंचार्षेय प्रवरान्वितां भार्गवस गोत्रोद्भवीं सर्वालंकारवतीं सकल सुरांगना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं आनंद गुणात्मिकां मूल प्रकृति रूपां उत्तर फल्गुनी नक्षत्रे कन्या रासौ जातां भृगोः संकल्पतनयां श्रीदेवी नाम्नीं कन्यां वृणीमहे वृणीध्वं दास्यामि ऋग्यजुस्सामाधर्वगण सकल वेद शाखाध्यागिनीं काश्यप आवत्सारणैध्ववत्रगाऋषेय प्रवरान्वितां
काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवित पादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गीं रेवती नक्षत्रे मीनरासौ जातां कश्यप प्रजापते संकल्पतनयां भूदेवी नाम्नीं कन्यां वृणीमहे वृणीध्वं दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगेशगां कन्यां सलङ्कृतां साध्वीं सुशीलाकसुमेधसे प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरः सर्वभूताः साक्षिणः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु।
सृजतां तन्त्रयो वेद अन्वसृज्यन्तां तान् हस्ते कुरुताम् अथ सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिः सोमगुं राजानमसृजतां तन्त्रयो वेद अन्वसृज्यन्तां तान् हस्ते कुरुताम् अथ सीता सावित्रीं भूदेव्यै नमः माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तः सुमुहूर्तोऽस्तु। సిక్కరి పెండ్లి కొడుకు చేరి చూతము ముగ్గి సదమదములై ఉన్నాడట. సిక్కరి పెండ్లి కొడుకు చేరి చూతము ముగ్గి సదమదములై ఉన్నాడట. సిగ్గరి పెండ్లి కొడుకు చేరి చూతము చేరి చూతము చీనురాడు గద్దరి తన లాగులు అందము నీడు. వత్తి కిట్టిరమ్మనరే వచ్చీనురాడు గద్దరి తన లాగులు కందము నీడు. బదులో నిజమో కాని పచ్చి వెచ్చి చేతల ఒత్తికతో బండు బండై ఉన్నాడట. బదులో నిజమో కాని పచ్చి వెచ్చి చేతల ఒత్తికతో బండు బండై ఉన్నాడట. సిగ్గరి పెండ్లి కొడుకు చేరి చూదము చేరి చూదము. तेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देव सविता प्रसव इमं मे वर्णश्रुति हवमत्यातं मृडगां त्वामवस्युराचके स्वाहा दत्वागामि ब्रह्मणा वन्दमानस्तदाशा आस्ते गतमानो हविर्भिः अहेडमानो वर्णे हवोत्तिरुषकं समान आगप्रमोषि स्वाहा त्वन्नो अग्ने वर्णस्य विद्वान् देवस्य हेडो पगासश्रेष्ठाः यजिष्ठो वह्नितमश्रोषुतानो विश्वात्वेषागं सिप्रममुक्त्यस्मत् स्वाहा सत्वन्नो अग्ने वमो भवति नेदिष्ठो अस्यावशसोऽप्युष्टौ अवयक्ष्मणो वर्णकं मृडानो भीमलीकुकं सहवोरयेति स्वाहा चित्तञ्च स्वाहा चित्तिश्च स्वाहा आकूतञ्च स्वाहा आकूतिश्च स्वाहा विज्ञातञ्च स्वाहा विज्ञानञ्च स्वाहा मनश्च स्वाहा चक्रीश्च स्वाहा दर्शश्च स्वाहा पूर्णमासश्च स्वाहा बृहच्च स्वाहा रथन्तरञ्च स्वाहा ओं भो स्वाहा ओं भव स्वाहा भोगुंसव स्वाहा ओं भूर्भवस्व स्वाहा आदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासावीः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नो लाजहोमं होष्येति तेन मन्यस्व
हनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देव सवित प्रसभा इमान् लाजानामित्यभिगारिका इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् इयं नार्युपप्रूते क्नो लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् इयं नार्युपप्रूते क्नो लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् इयं नार्युपप्रूते क्नो लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भवस्वाहा ओम सुवस्वाहा ओम भूर्भवस्वस्वाहा अतदेन्वमक्कस्ताः नुमदेन्वमक्कस्ताः सरस्वतेन्वमक्कस्ताः देवसविदप्रासावे स्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ सर्वप्रायश्चित्तार्थम् अतो देवाद वैष्णवाहुदेर्होष्ये अतिदेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसभा ओम अतो देवा अवन्तनो गितो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिस्वाहा इदं विष्णुर्विचक्रमे त्रयधानदधे पदं समूढमस्य पागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव दक्षराददग् स्वाहा तद्विप्रासो विवन्यवोजाकृपागं सस्समिन्धते विष्णोरयत्परमं पदग् स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा भोगं सुवः स्वाहा ॐ भूर्भुवः स्वाहा अतदेन्वमक्कस्ताः नुमदेन्वमक्कस्ताः सरस्वतेन्वमक्कस्ताः कर्मसाद्गुण्यार्थम् उपरिष्टादन्त होमं होष्येति तेन मन्यस्वा नुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसभाम् यदस्य कर्मणोत्यरीरितं विद्वान्यो नमहाकरम् अग्नगे स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतगे स्वाहा गिन्म आत्मनो बिन्दाभूदग्निस्तत्पुनराः जातवेदावितर्शनि स्वाहा पुनरग्निश्चक्षुरदात् पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विनागमं चक्षुरादत्तमक्ष्यो स्वाहा इष्टेभ्यः स्वाहा वशनिष्टेभ्यः स्वाहा विहशतं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौराध्यै स्वाहा दैवेभ्यः स्वाहा तनोभ्यः स्वाहा वृद्ध्यै स्वाहा समर्थ्यै स्वाहा सर्वसमर्थ्यै स्वाहा महि स्वाहा समितसि तेजोसि तेजोमगिदेहि स्वाहा गमस्य देमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य देमहि चक्षुर्मे पाहि स्वाहा सोमस्य देमहि चित्तं मे पाहि स्वाहा वायोर्थे महि प्राणान् मे पाहि स्वाहा ब्रह्मणो देमहि बुद्धिं मे पाहि स्वाहा सप्तदयक्ते समितः सप्तजिह्वा सप्तर्षिगः सप्तधाम प्रगाणि सप्तहोत्रा सप्तधात्वा गन्ध सप्तगो नीराप्रण स्वाहा कृतेन स्वाहा अग्निर्भुक्तग् स्वाहा वेदिर्भुक्तग् स्वाहा द्योर्भुक्तग् स्वाहा पृथिवीभुक्तग् स्वाहा अग्निर्जीर्णं वेदिर्जीर्णं द्यौर्जीर्णं पृथिवी जीर्णं ओषधवनस्पतिगन्धर्वाप्सरसश्चैव जीर्णग् स्वाहा प्रधानभित्वादनष्टभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा आद्यशेषमिन्द्राय जुहोमि स्वाहा अग्निस्तृप्यतो वेदिस्तृप्यतो द्योस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्मात्यास्तृप्यन्ताम् ओषधवनस्पतिगन्धर्वाप्सरश्चैव तृप्यन्ताम् मे दक्षिणपितरपितामहः प्रपितामहः साक्षयमस्तृप्यन्ताम् तदेन्वमक्कस्तामदेन्वमक्कस्तादवाय देवताभ्यो नमः जहोमि प्राच्यां दक्षिणागां प्रदेच्यां ऊर्ध्वागाम् अधरागां पश्चिमतः परदेवपनगा दक्षिणतः परदेवपनगा उत्तरतः परदेवपनगा पश्चिमतः दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि
सर्वान् परिसमोह्य ग्रन्थिं विसृज्य अपौपस्पृश्याद्भिप्रोक्ष्याम् आप्यागन्तामिति जुहोतिम् आप्यागन्तामाप ओषधयो मरुतां वृषतिगस्तदिवं गच्छ ततो नो वृष्टिमेर्गस्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम् जमदग्ने कस्य पश्यत्रिकाकुशं यद्देवानां त्रिकाकुशं तन्मे अस्मत्रिकाकुशं दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रिकाकुशम् आपोहिष्ठामयो भवस्तान ऊर्जे दधातनां महेरनागचक्षुषे यो वश्यवतमोरहस्तस्य भाजगते हनः वसतेरिव मातरः तस्मा अरङ्गमामवो यस्य क्षया गजिन्वथाम् आपो जनयथा जनः आपो जनयथा जनः मन्त्रहीनं क्रियाहीनं देव परिपूर्णं ततस्तुते प्रागश्चित्तानि शेषानि होमकर्मात्मकानि वेयानि तेषां शेषाणां कृष्णानुस्मरणं परं कागेन वाचा रथेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः पुनः पातिर्ख्यातं समर्पयामि ब्रह्मणे नमः प्रोपहार निवेदयामि सर्वोपचारान् समर्पयामि सर्वं श्रीभूनीलासमेत श्री श्रीनिवासार्पणमस्तु।
కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి